पुरोहितं यज्ञस्य देवमृत्युयम् होतारं रत्नधारम् साक्षात् प्रमाणाय विष्णोरविततेजसे आद्याय सर्वदेवानां ऋग्वेदाय नमो नमः। श्वेतवर्णस्याद्विभुजो राजभाननः अक्षमालाधरः सौम्यः प्रीतो व्याख्यापनोऽद्यतः। ओम श्रीमत्परमहंसविराजकाचार्यवर्या भगवान् यमनियमासन प्राणायाम प्रत्याहार धारणा ध्यान समाधिष्ठान योगानुष्ठान निष्ठा तपश्चक्रवर्ती अनाद्य विच्छिन्न श्री शंकराचार्य परंपरा प्राप्ता षड्दर्शन स्थापनाचार्य व्याख्यान सिंहासनाधीश्वर सकल निगमागमसारदया सांख्यत्रय प्रतिपादक वैदिक मार्ग प्रवर्तक सर्वतंत्र स्वतंत्र आदिराजधानी विद्यानगर महाराजधानी कर्नाटक सिंहासन प्रतिष्ठापनाचार्य श्रीमद्राजाधिराज गुरु भूमंडलाचार्य ऋष्यशृंगपुरवराधीश्वर तुंगभद्रातीरवासी श्रीमद्विद्याशंकरपादपद्माराधक श्रीमद्जगद्गुरु श्रीमद्विद्यातीर्थ महास्वामी गुरुकुल कमल संजाता श्रीमद्जगद्गुरु श्री भारती तीर्थ महास्वामिनां तत्कर कमल संजाता श्रीमद्जगद्गुरु श्री विजयेश्वर भारती महास्वामिनां च चरणारविन्दयोः साष्टांग प्रणामान् समर्पयामः। प्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रकृतिरेणस्य परस्य महेश्वरः ज्योतिर्वाङ्गशमे युगे अवामर्थैः गतीनां ब्रह्मा भवति सारथिः। सर्वदेवत्यमिमे वासः सर्वा एव देवताः प्रीणाति। ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम गणानां त्वा गणानां त्वा गणपतिं गणपतिं त्वा गणानां त्वा गणपतिं त्वा गणपतिं हवामहे गणपतिं त्वा गणपतिं हवामहे गणपतिं गणपतिं हवामहे कविं हवामहे गणपतिं हवामहे कविं गणपतिमिते गणपतिं हवामहे कविं हवामहे कविं कवीनां कविं हवामहे कविं कवीनामुपमश्रवस्तमं कवीनामुपमश्रवस्तमं कवीनामुपमश्रवस्तमम् उपमश्रवस्तममित्यपमश्रवः तमम् ज्येष्ठराजं ब्रह्मणां ज्येष्ठराजं ब्रह्मणां
ब्रह्मणो ब्रह्मणो ब्रह्मणान् ज्येष्ठराजं ज्येष्ठराजं ब्रह्मणां ब्रह्मणः ज्येष्ठराजमितज्येष्ठराजं ब्रह्मणां ब्रह्मणो ब्रह्मणो ब्रह्मणां ब्रह्मणां ब्रह्मणस्पते पते ब्रह्मणो ब्रह्मणां ब्रह्मणां ब्रह्मणस्पते ब्रह्मणस्पते पते ब्रह्मणो ब्रह्मणस्पत आनो न आपते ब्रह्मणो ब्रह्मणस्पत आनाः पत आनो न आपते पत आनः शृण्वन् शृण्वन्न आपते पत आनः शृण्वन् आनाः न शृण्वन् शृण्वन्नो न शृण्वन्नोतिभिरोतिभिः शृण्वन्नो न शृण्वन्नोतिभिः शृण्वन्नोतिभिरोतिभिः शृण्वन् शृण्वन्नोतिभिः सेदसेदोतिभिः शृण्वन् शृण्वन्नोतिभिः सेद ऊतिभिः सेदसेदोतिभिरोतिभिः सेदसादनं सदनं सेदोतिभिरोतिभिः सेदसादनम् ऊतिभिरित्यूतिभिः सेदसादनं सदनं सेदसेदसादनं सदनमिति सदनं प्रणो नः प्रप्रणो देवी देवी नः प्रप्रणो देवी नो देवी देवी नो देवी सरस्वती सरस्वती देवी नो देवी सरस्वती देवी सरस्वती सरस्वती देवी देवी सरस्वती बाजे भर बाजे भिः सरस्वती देवी देवी सरस्वती बाजे भिः सरस्वती बाजे भर बाजे भः सरस्वती सरस्वती बाजे भर बाजनी एवते बाजनी एवते बाजे भः सरस्वती सरस्वती बाजे भर बाजनी एवते वाजे भर बाजनी एवते बाजनी एवते बाजे भर बाजे भर बाजनी एवते वाजनी एवते ते बाजनी एवते धीनामवित्र्यवित्र्ये धीनां धीनामवित्र्यवत्तवत्तवित्रे धीनां धीनामवित्र्यवतो अवित्र्यवत्तवत्तवित्र्यवित्र्यवतो अवत्वित्यवतो ओम अग्निमे एळे एळे अग्निमग्निमे एळे पुरोहितं पुरोहितमेळे अग्निमग्निमे एळे पुरोहितं एळे पुरोहितं पुरोहितमेळ एळे पुरोहितं यज्ञस्य यज्ञस्य पुरोहितमेळ एळे पुरोहितं यज्ञस्य पुरोहितं यज्ञस्य यज्ञस्य पुरोहितं पुरोहितं यज्ञस्य देवं देवं यज्ञस्य पुरोहितं पुरोहितं यज्ञस्य देवं पुरोहितमिते पुरोहितं यज्ञस्य देवं देवं यज्ञस्य यज्ञस्य देवमृत्युजमृत्युजं देवं यज्ञस्य यज्ञस्य देवमृत्युजं देवमृत्युजमृत्युजं देवं देवमृत्युजं ऋत्विजमित्रत्विजं होतारं रत्नधातमं रत्नधातमं होतारं होतारं रत्नधातमं रत्नधातममिते रत्नधातमम् अग्निः पूर्वेभिः पूर्वेभिरग्निरग्निः पूर्वेभिरऋषभिरऋषभिः पूर्वेभिरग्निरग्निः पूर्वेभिरऋषभिः पूर्वेभिरऋषभिरऋषभिः पूर्वेभिः पूर्वेभिरऋषभिरीड्य एड्यऋषभिः पूर्वेभिः पूर्वेभिरऋषभिरीड्याः ऋषभिरेड्य एड्यऋषभिरऋषभिरेड्यो नूतनैर्नूतनैरेड्यऋषभिरऋषभिरेड्यो नूतनैः ऋषभिरित्रषभिः एड्यो नूतनैर्नूतनैरेड्य एड्यो नूतनैरुदोतनूतनैरेड्य एड्यो नूतनैरुता नूतनैरुदोतनूतनैर्नूतनैरुता उतेत्युत स देवान् देवान् स देवान् एहे हा देवान् स देवान् एह देवान् एहे हा देवान् देवान् एह वक्षति वक्षति हा देवान् देवान् एह वक्षति एह इह वक्षति वक्षति हेह वक्षति वक्षतेति वक्षति अग्निना रजं रजमग्निना रजमश्नवदष्टवद्रजमग्निना रजमश्नवत् रजमश्नवदष्टवद्रजं रजमश्नवत्पोषं पोषमष्टवद्रजं रजमश्नवत्पोषम् अश्नवत्पोषं पोषमश्नवदष्टवत्पोषमेवैव पोषमश्नवदष्टवत्पोषमेव पोषमेवैव पोषं पोषमेव दिवे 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 दिव एव पोषं पोषमेव दिवे दिवे एव दिवे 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 दिव एवैव दिवे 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 दिव इति दिवे दिवे यशसं वीरवत्तमं वीरवत्तमं यशसं यशसं वीरवत्तमं वीरवत्तमविते वीरवत्तमम् अग्नेयं यमग्नेयं यज्ञं यज्ञं यमग्नेयं यज्ञं यं यज्ञं यज्ञं यं यज्ञमद्धरमद्धरं यज्ञं यं यज्ञमद्धरं यद्दमद्धरमद्धरं यद्दं यद्दमद्धरं विश्वतो विश्वतो अद्धरं यद्दं यद्दमद्धरं विश्वताः अद्धरं विश्वतो विश्वतो अद्धरमद्धरं विश्वतः परिभोः परिभोर्विश्वतो अद्धरमद्धरं विश्वतः परिभोः विश्वतः परिभोः परिभोर्विश्वतो विश्वतः परिभोरस्य परिभोर्विश्वतो विश्वतः परिभोरसि
परिभोरस्य परिभोः परिभोरसि परिभोरिति परिभोः असीत्यसि स इदित् स इद्देवेषु देवेष्वित् स इद्देवेषु इद्देवेषु देवेष्विद्देवेषु गच्छति गच्छति देवेष्विद्देवेषु गच्छति देवेषु गच्छति गच्छति देवेषु देवेषु गच्छति गच्छतीति गच्छति अग्निर्होता होता अग्निरग्निर्होता कविक्रतुः कविक्रतुर्होता अग्निरग्निर्होता कविक्रतुः होता कविक्रतुः कविक्रतुर्होता होता कविक्रतुः सत्यः सत्यः कविक्रतुर्होता होता कविक्रतुः सत्यः कविक्रतुः सत्यः सत्यः कविक्रतुः कविक्रतुः सत्यश्चित्रश्रवस्तवश्चित्रश्रवस्तवः सत्यः कविक्रतुः कविक्रतुः सत्यश्चित्रश्रवस्तमः कविक्रतुरिते कविक्रतुः सत्यश्चित्रश्रवस्तमश्चित्रश्रवस्तमः सत्यः सत्यश्चित्रश्रवस्तमः चित्रश्रवस्तम इति चित्रश्रवः तमः देवो देवेभर्देवेभर्देवो देवो देवेभरागमद्यमदा देवेभर्देवो देवो देवेभरागमत् देवेभरागमद्यमदा देवेभर्देवेभरागमत् आगमत् गमदिति गमत् यदङ्गाङ्गजद्यदङ्गदाशुषे दाशुषेऽङ्गजद्यदङ्गदाशुषे अङ्गदाशुषे दाशुषेऽङ्गाङ्गदाशुषे त्वं त्वं दाशुषेऽङ्गाङ्गदाशुषे त्वं दाशुषे त्वं त्वं दाशुषे दाशुषे त्वमग्ने त्वं दाशुषे दाशुषे त्वमग्ने त्वमग्ने त्वं तमग्ने भद्रं भद्रमग्ने त्वं तमग्ने भद्रम् अग्ने भद्रं भद्रमग्ने अग्ने भद्रं करिष्यसि करिष्यसि भद्रमग्ने अग्ने भद्रं करिष्यसि भद्रं करिष्यसि करिष्यसि भद्रं भद्रं करिष्यसि करिष्यसीति करिष्यसि तवेदित्तव तवेत्तत्तदित्तव तवेत्तत् इत्तत्तदित्तत् सत्यं सत्यं तदित्तत् सत्यं तत्सत्यं सत्यं तत्तत् सत्यमङ्गिरोङ्गिरः सत्यं तत्तत् सत्यमङ्गिरः सत्यमङ्गिरोङ्गिरः सत्यं सत्यमङ्गिरः अङ्गिर इत्यङ्गिरः उपत्वात्वोपोपत्वाग्नेऽग्ने त्वोपोपत्वाग्ने त्वाग्नेऽग्ने त्वाग्ने दिवे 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 अग्ने त्वाग्ने दिवे दिवे अग्ने दिवे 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 अग्ने अग्ने दिवे दिवे दोषा अवस्तर्दिवे दिवे अग्ने अग्ने दिवे दिवे दोषा अवस्तः दिवे दिवे दोषा अवस्तर्दोषा अवस्तर्दिवे दिवे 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 दोषा अवस्तर्धया धिया दोषा अवस्तर्दिवे दिवे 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 दोषा अवस्तर्धया दिवे दिव इति दिवे दिवे दोषा अवस्तर्धया धिया दोषा अवस्तर्दोषा अवस्तर्धया वजं वजं धिया दोषा अवस्तर्दोषा अवस्तर्धया वजं दोषा अवस्तरित दोषा अवस्तः ध्वजा वजं वजं ध्वजा ध्वजा वजं वजमिते वजं नमो भरन्तो भरन्तो नमो नमो भरन्त एमसे मस्या भरन्तो नमो नमो भरन्त एमसे भरन्त एमसे मस्या भरन्तो भरन्त एमसे एमसे इमसेति इमसे राजन्तमध्वराणां राजन्तमध्वराणां गोपां गोपामध्वराणां राजन्तमध्वराणां गोपाम् अध्वराणां गोपां गोपामध्वराणां गोपामृतस्य ऋतस्य गोपामध्वराणां गोपामृतस्य गोपामृतस्य ऋतस्य गोपां गोपामृतस्य देदिविं देदिविमृतस्य गोपां गोपामृतस्य देदिविं ऋतस्य देदिविं देदिविमृतस्य ऋतस्य देदिविं देदिविमिति देदिविं वर्धमानं स्वे स्वे वर्धमानं वर्धमानं स्वेदमे दमे स्वे वर्धमानं वर्धमानं स्वेदमे स्वेदमे दमे स्वे स्वेदमे दम इति दमे सनो नस्य सनः पितेव पितेव नस्य सनः पितेव नः पितेव पितेव नो नः पितेव सूनवे सूनवे पितेव नो नः पितेव सूनवे पितेव सूनवे सूनवे पितेव पितेव सूनवे ज्ञे सूनवे पितेव पितेव सूनवे ज्ञे पितेवेति पिता इव सूनवेग्ने सूनवे सूनवेग्ने सूपाजनः सूपाजनोग्ने सूनवे सूनवेग्ने सूपाजनः अग्ने सूपाजनः सूपाजनोग्ने सूपाजनो भव भव सूपाजनोग्ने सूपाजनो भव सूपाजनो भव भव सूपाजनः सूपाजनो भव सूपाजन इति सूपाजनः भवेत भव सचस्वानो नः सचस्व सचस्वानः स्वस्तजय स्वस्तजय नः सचस्व सचस्वानः स्वस्तजय न स्वस्तजय स्वस्तजय नो न स्वस्तजय स्वस्तज इति स्वस्तजय वाज वाज आहयाह्यो वाज वाजो वाज वाज आह दर्शत दर्शत जाह्यो वाजो वाज वाज आह दर्शत
Hey.